हरि ओं सहस्रशीर्षः पूरुकः सहस्रताक्षः सहस्रपातसभूमिगुं सर्वतः स्फित्वा अत्यातिदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतः यच्च भाव्यं उतामृतमशेषानो जदन्नेनातिरोहति एतावानस्य महिमा तो जायांश पुरुषः पादयोषः विसर्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदेतपुरुषः पादयोषिः भवत् पुनः ततो विक्वङ्गव्याक्रमत्साशशासने अभि ततो विराड जायत विराजो अधिपुरुषः स जातोत्यारिचत् पश्चात् भूमिमथो पुरः तस्मादज्ञात सर्वभूतं संभृतं प्रखद्दाज्यं पशुस्ताश्चक्रे वाजव्यानारण्यग्राम्याश्च ये तस्मादज्ञात सर्वभूतं मृतिसामानि जग्निरे छन्दाघूंसि जग्निरे तस्मादजुषु तस्मादजायत तस्मादस्रवः अजजन्त जैकेजो भय्यादत गावो जग्निरे तस्माज्जाता अजावयं तं जज्ञं बृहति प्रोक्षणं पुरुषं जातमग्रतः तेन देवा अजन्त साध्यारिखश्च यत्पुरुषं व्यादद्धो कतिधा व्याकल्पयनं मुखं किमस्यासीत् किं बाहु किमृपादा उच्यते ब्राह्मणो शमुखमासिद्रबाहुराजन्यकृत कुरु तद्यदवेशपद्भ्याभ्यां घुंशूद्रो अजायत चन्द्रमा मनसो जातक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणास्मुखादग्निरजायत नाभ्यामासदन्तरिक्षगुंशिष्णुध्योषमर्वदत्पद्भ्यां भूमिः दीर्घश्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखां देवां जग्मतन् वदद्वसन्तोऽस्यासिदाज्यं गृक्मेद्म शरद्भिः सप्ताशिशासनपरिधयत्रिसप्तमेधकृतां देवां यज्ञं तन्वानामवधनपुरुखं पशुं यज्ञेन जग्मयन्त देवास्तानि धर्माणि प्रथमान्यः सन्नं तेहनाकं महिमान सचन्त्यत्र पूर्वे साध्या सन्ति देवाः अदभ्यसम्भृतत्प्रथवीरसा स च विश्वकर्मणा समर्वताग्रे तस्यं दृष्ट्वा भीतधूपमेति तन्मर्तश्च देवात्मजानम् अग्रे वैदामहितं पुरुखं महात्मादित्यवर्णं तमस्तपर्शातत त्वमेव विदित्वाति मृत्युर्मेति नान्या पन्था विद्यते अजनाय प्रजापतिसृजति गर्भे अन्तर्जायमानो बहुधा विजयते तस्यां योनि परिपश्यन् हतस्भुवानि विस्रवां यो देवेभ्यो वातपति यो देवानां पुरोहिता पूर्वे यो देवेभ्यो जातो